ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनशृण्वन्नोतिभिः श्रीदसादनम् ॐ महागणाधिपतये नमः श्रीज्येष्ठा देवी सहित शनैश्चर पूजा विधानम् आगमार्थम् तु देवानाम् गमनार्थम् तु रक्षसाम् कुरु घण्टारवम् तत्र देवताञ्छनम् इति घण्टानादम् कृत्वा दीपम् प्रज्वाल्य आचम्या केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः सङ्कर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षजाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अयं मुहूर्तः सुमुहूर्तोऽस्त्विति भवन्तो महान्तोऽनुगृह्णन्तु अयं मुहूर्तः सुमुहूर्तोऽस्तु तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम अनन्याश्चिन्तयन्तो माम् ये जनाः पर्युपासते तेषाम् नित्याभियुक्तानाम् योगक्षेमम् वहाम्यहम् श्रुते सकलकल्याणभाजनम् यत्र जायते पुरुषम् तमजम् नित्यम् व्रजामि शरणम् हरिम् सर्वदा सर्वकार्येषु नास्ति तेषाम् अमङ्गलम् येषाम् हृदि स्थो भगवान् मङ्गलायतनम् हरिः लाभस्तेषाम् जयस्तेषाम् कुतस्तेषाम् पराभवः येषामिन्दीवरस्यामो हृदयस्थो जनार्दनः आपदामपहर्तारम् दातारम् सर्वसम्पदाम् लोकाभिरामम् श्रीरामम् भूयो भूयो नमाम्यहम् यः शिवो नाम रूपाभ्याम् या देवी सर्वमङ्गला तयोः संस्मरणात् पुंसा सर्वतो जयमङ्गलम् सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षः पालचन्द्रो गजाननः वक्रतुण्डः सूर्पकर्णो हेरम्भस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते अभीप्सितार्थसिद्ध्यर्थम् पूजितो यः सुरैरपि सर्वविघ्नच्छिदे तस्मै गणाधिपतये नमः
उत्तिष्ठन्तु भूतपिशाचाः एते भूमिभारकाः एतेषामविरोधेन ब्रह्मकर्म समारभे। ॐ दैवी गायत्री छन्दः प्राणायामे विनियोगः। ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ यनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओमापो ज्योतिरसोऽमृतम् ब्रह्म भूर्भुवः सुवरोम् अथ सङ्कल्पः। मम उपात्तदुरितक्षयद्वारा श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थम् विशेषेण श्रीशनैश्चरग्रहदेवतामुद्दिश्य श्रीशनैश्चरग्रहदेवताप्रीत्यर्थम् अस्मिन् शुभदिने शोभने मुहूर्ते शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरणे एवं गुणविशेषणविशिष्टायाम् शुभतिथौ मम सहकुटुम्बस्य अस्माकम् सहकुटुम्बानाम् च क्षेमस्थैर्यधैर्यविजय आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थम् धर्मार्थकाममोक्षचतुर्विधफलपुरुषार्थसिद्ध्यर्थम् धनकनकवस्तुवाहनादिसकलसम्पदावाप्त्यर्थम् सत्सन्तानसौभाग्यफलावाप्त्यर्थम् पुत्रपौत्राभिवृद्ध्यर्थम् सकलकार्यानुकूलसिद्ध्यर्थम् शत्रुकृतप्रयोगनिवारणार्थम् गोचारेण पीडाकारक अरिष्टकारक उपद्रवकारक सर्वग्रहोपशान्त्यर्थम् सर्वरोगबाधानिवारणार्थम् यावज्जीवम् शनिपीडानिवारणार्थम् श्रीज्येष्ठा देवी सहित शनैश्चरदेवतामुद्दिश्य श्रीशनैश्चरदेवताप्रीत्यर्थम् यथाशक्ति ध्यानावाहनादि षोडशोपचार शनिपूजाम् करिष्ये। आदौ निर्विघ्नेन परिसमाप्त्यर्थम् गणाधिपतिपूजाम् करिष्ये। तदङ्गत्वेन कलशपूजाम् करिष्ये। कलशम् गन्धपुष्पाक्षतैरभ्यर्च तदुपरि हस्तम् निधाय कलशस्य मुखे विष्णुः कण्ठे रुद्रः समाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणाः स्मृताः। कुक्षौ तु सागराः सर्वे सप्तद्वीपा वसुन्धरा। ऋग्वेदोधयजुर्वेदः सामवेदोऽध्यधर्मणः। अङ्गैश्च सहिताः सर्वे कलशाम्बुसमाश्रिताः। आयान्तु देवपूजार्थम् दुरितक्षयकारकाः। गङ्गे च यमुने चैव गोदावरि सरस्वती नर्मदे सिन्धुकावेरि जलेऽस्मिन् सन्निधिम् कुरु। कलशोदकेन पूजाद्रव्याणि देवमण्टपम् आत्मानम् सम्प्रोक्ष्य। अथ गणाधिपतिपूजा। ॐ गणानाम् त्वा गणपतिगुम् हवामहे कवीम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनशृण्वन्नोतिभिः शीलसादनम् महागणाधिपतिम् ध्यायामि आवाहयामि आसनम् समर्पयामि अर्घ्यम् समर्पयामि
काव्यम् समर्पयामि, आचमनीयम् समर्पयामि, स्नानम् समर्पयामि, स्नानानन्तरम् आचमनीयम् समर्पयामि, वस्त्रम् समर्पयामि, यज्ञोपवीतम् समर्पयामि, गन्धान् धारयामि, गन्धस्योपरि अलङ्करणार्थम् हरिद्राकुङ्कुमम् समर्पयामि, पुष्पैः पूजयामि। ॐ सुमुखाय नमः, ॐ एकदन्ताय नमः, ॐ कपिलाय नमः, ॐ गजकर्णिकाय नमः, ॐ लम्बोदराय नमः, ॐ विकटाय नमः, ॐ विघ्नराजाय नमः, ॐ गणाधिपाय नमः, ॐ धूमकेतवे नमः, ॐ गणाध्यक्षाय नमः, ॐ फालचन्द्राय नमः, ॐ गजाननाय नमः, ॐ वक्रतुण्डाय नमः, ॐ शूर्पकर्णाय नमः, ॐ हेरम्बाय नमः, ॐ स्कन्दपूर्वजाय नमः इति महागणाधिपतये नानाविधपरिमळपत्रपुष्पाणि समर्पयामि। धूपमाघ्रापयामि, दीपम् दर्शयामि, अथ नैवेद्यम्। ॐ भूर्भुवः सुवः तत्सवितुर्वरेण्यम्, भर्गो देवस्य धीमहि, धियो यो नः प्रचोदयात्। देवसवितः प्रसुवा सत्यम् त्वत्तेन परिषिञ्चामि। अमृतमस्तु, अमृतोपस्तरणमसि स्वाहा। ॐ प्राणाय स्वाहा, ॐ अपानाय स्वाहा, ॐ यानाय स्वाहा, ॐ उदानाय स्वाहा, ॐ समानाय स्वाहा, ॐ ब्रह्मणे स्वाहा। महागणाधिपतये यत्किञ्चित् नैवेद्यम् समर्पयामि, मध्ये मध्ये पानीयम् समर्पयामि, ताम्बूलम् समर्पयामि, कर्पूरनीराजनम् दर्शयामि, आचमनीयम् समर्पयामि। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा, निर्विघ्नम् कुरु मे देव सर्वकार्येषु सर्वदा इति महागणाधिपतये मन्त्रपुष्पम् समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि च, तानि तानि प्रणश्यन्ति प्रदक्षिणम् पदे पदे इति आत्मप्रदक्षिणनमस्कारान् समर्पयामि, सर्वोपचारान् समर्पयामि। यस्य स्मृत्या च नामोक्त्या तपः पूजा क्रियादिषु न्यूनम् सम्पूर्णताम् याति सद्यो वन्दे तमच्युतम्। मन्त्रहीनम् क्रियाहीनम् भक्तिहीनम् गणाधिपा, यत्पूजितम् मया देव परिपूर्णम् तदस्तु ते। अनया षोडशोपचारपूजया भगवान् सर्वदेवात्मकः श्रीमहागणाधिपतिः सुप्रीतः सुप्रसन्नो वरदो भवतु। गणाधिपतिप्रसादम् शिरसा गृह्णामि। तदनन्तरम् शनिपूजाम् करिष्ये, ध्यानम् नीलाञ्जनसमाभासम् रविपुत्रम् यमाग्रजम्, छायामार्ताण्डसम्भूतम् तम् नमामि शनैश्चरम्। शनैश्चरग्रहम् नीलवर्णम्, नीलगन्धम्, नीलपुष्पम्,
नीलमाल्याम्बरधरम् नीलक्षत्रध्वजरथपताकादिशोभितम् दिव्यरथसमारूढम् मेरुम् प्रदक्षिणम् कुर्वाणम् चापासनस्थम् प्रत्यङ्मुखम् वृद्धवाहनम् चतुर्भुजम् शूलायुधधरम् सौराष्ट्रदेशाधिपतिम् काश्यपसगोत्रम् प्रमोदूतनाम संवत्सर पुष्यकृष्ण अष्टमी स्थिरवासर प्रयुक्तम् स्वातीनक्षत्रे जातम् मकरकुम्भराश्याधिपतिम् किरीटिनम् सुखासीनम् पत्नी पुत्रपरिवारसमेतम् ग्रहमण्डले प्रविष्टम् अस्मिन्नधिकरणे धनुराकारमण्डले स्थापित अयः प्रतिमारूपेण शनैश्चरग्रहम् आवाहयामि स्थापयामि पूजयामि श्यमग्निरग्निभिस्करच्छन्नस्तपतु सूर्यः संवातो वात्परप अपश्रितः ॐ कृष्णाङ्गाय नमः आवाहयामि शमग्निरग्निभिस्करच्छन्नस्तपतु सूर्यः संवातो वात्परप अपश्रितः ॐ नीलाय नमः आसनम् समर्पयामि शमग्निरग्निभिस्करच्छन्नस्तपतु सूर्यः संवातो वात्परप अपश्रितः ॐ श्वेतकण्ठाय नमः हस्तयोः अर्घ्यम् समर्पयामि शमग्निरग्निभिस्करच्छन्नस्तपतु सूर्यः संवातो वात्परप अपश्रितः ॐ नीलमयूखाय नमः पादयोः पाद्यम् समर्पयामि शमग्निरग्निभिस्करच्छन्नस्तपतु सूर्यः संवातो वात्परप अपश्रितः ॐ नीलोत्पलश्यामाय नमः मुखे आचमनीयम् समर्पयामि शमग्निरग्निभिस्करच्छन्नस्तपतु सूर्यः संवातो वात्परप अपश्रितः ॐ नीलदेहाय नमः पञ्चामृतस्नानम् समर्पयामि शमग्निरग्निभिस्करच्छन्नस्तपतु सूर्यः संवातो वात्परप अपश्रितः ॐ शनैश्चराय नमः शुद्धोदकस्नानम् समर्पयामि शमग्निरग्निभिस्करच्छन्नस्तपतु सूर्यः संवातो वात्परप अपश्रितः ॐ दीप्यमानजटाधराय नमः वस्त्रयुग्मम् समर्पयामि शमग्निरग्निभिस्करच्छन्नस्तपतु सूर्यः संवातो वात्परप अपश्रितः ॐ पुरुषगात्राय नमः यज्ञोपवीतम् समर्पयामि शमग्निरग्निभिस्करच्छन्नस्तपतु सूर्यः संवातो वात्परप अपश्रितः ॐ स्थूलरोमाय नमः आभरणानि समर्पयामि शमग्निरग्निभिस्करच्छन्नस्तपतु सूर्यः संवातो वात्परप अपश्रितः ॐ नित्याय नमः गन्धम् समर्पयामि शमग्निरग्निभिस्करच्छन्नस्तपतु सूर्यः संवातो वात्परप अपश्रितः ॐ धूर्ताय नमः अक्षतान् समर्पयामि शमग्निरग्निभिस्करच्छन्नस्तपतु सूर्यः संवातो वात्परप अपश्रितः ॐ सदा तृप्ताय नमः पुष्पाणि पूजयामि अथ अष्टोत्तरशतनाम पूजा ॐ शनैश्चराय नमः ॐ शान्ताय नमः
ॐ सर्वाभीष्टप्रदायिने नमः, ॐ शरण्याय नमः, ॐ वरेण्याय नमः, ॐ सर्वेशाय नमः, ॐ सौम्याय नमः, ॐ सुरवन्द्याय नमः, ॐ सुरलोकविहारिणे नमः, ॐ सुखासनोपविष्टाय नमः, ॐ सुन्दराय नमः, ॐ घनाय नमः, ॐ घनरूपाय नमः, ॐ घनाभरणधारिणे नमः, ॐ घनसारविलेपाय नमः, ॐ खद्योताय नमः, ॐ मन्दाय नमः, ॐ मन्दचेष्टाय नमः, ॐ महनीयगुणात्मने नमः, ॐ महेशाय नमः, ॐ छायापुत्राय नमः, ॐ शर्वाय नमः, ॐ शरतूनीरधारिणे नमः, ॐ चरस्थिरस्वभावाय नमः, ॐ चञ्चलाय नमः, ॐ नीलवर्णाय नमः, ॐ नित्याय नमः, ॐ नीलाञ्जननिभाय नमः, ॐ नीलाम्बरविभूषाय नमः, ॐ निश्चलाय नमः, ॐ वेद्याय नमः, ॐ निधिरूपाय नमः, ॐ विरोधाधारभूमये नमः, ॐ वेदास्पदस्वभावाय नमः, ॐ वज्रदेहाय नमः, ॐ वैराग्यदाय नमः, ॐ वीराय नमः, ॐ वीतरोगभयाय नमः, ॐ विपत्परम्परेशाय नमः, ॐ विश्ववन्द्याय नमः, ॐ गुर्ध्रवाहाय नमः, ॐ गूढाय नमः, ॐ कूर्माङ्गाय नमः, ॐ कुरूपिणे नमः, ॐ कुत्सिताय नमः, ॐ गुणाढ्याय नमः, ॐ गोचराय नमः, ॐ अविद्यामूलनाशाय नमः, ॐ विद्याविद्यास्वरूपिणे नमः, ॐ आयुष्यकारणाय नमः, ॐ आपदुद्धर्त्रे नमः, ॐ विष्णुभक्ताय नमः, ॐ वशिने नमः, ॐ विविधागमवेदिने नमः, ॐ विधिस्तुत्याय नमः, ॐ वन्द्याय नमः, ॐ विरूपाक्षाय नमः, ॐ वरिष्ठाय नमः, ॐ गरिष्ठाय नमः, ॐ वज्राङ्कुशधराय नमः, ॐ वरराभयहस्ताय नमः, ॐ वामनाय नमः, ॐ ज्येष्ठापत्नीसमेताय नमः, ॐ श्रेष्ठाय नमः, ॐ मितभाषिणे नमः, ॐ कष्टौघनाशकाय नमः, ॐ पुष्टिदाय नमः, ॐ स्तुत्याय नमः, ॐ स्तोत्रगम्याय नमः, ॐ भक्तिवश्याय नमः, ॐ भानवे नमः, ॐ भानुपुत्राय नमः, ॐ भव्याय नमः, ॐ पावनाय नमः, ॐ धनुर्मण्डलसंस्थाय नमः, ॐ धनदाय नमः, ॐ धनुष्मते नमः, ॐ तनुप्रकाशदेहाय नमः, ॐ तामसाय नमः, ॐ अशेषजनवन्द्याय नमः, ॐ विशेषफलदायिने नमः, ॐ वशीकृतजनेशाय नमः, ॐ पशूनां पतये नमः, ॐ खेचराय नमः, ॐ खगेशाय नमः, ॐ घननीलाम्बराय नमः, ॐ काठिन्यमानसाय नमः, ॐ आर्यगणस्तुत्याय नमः, ॐ नीलच्छत्राय नमः, ॐ नित्याय नमः, ॐ निर्गुणाय नमः, ॐ गुणात्मने नमः, ॐ निरामयाय नमः,
ॐ निन्द्याय नमः ॐ वन्दनीयाय नमः ॐ धीराय नमः ॐ दिव्यदेहाय नमः ॐ दीनार्तिहरणाय नमः ॐ दैन्यनाशकराय नमः ॐ आर्यजनगण्याय नमः ॐ क्रूराय नमः ॐ क्रूरचेष्टाय नमः ॐ कामक्रोधधराय नमः ॐ कलत्रपुत्रशत्रुत्वकारणाय नमः ॐ परिपोषितभक्ताय नमः ॐ वरभीतिहराय नमः ॐ भक्तसङ्घमनोभीष्टफलदाय नमः ॐ शनैश्चराय नमः इति अष्टोत्तरशतनामपूजाम् समर्पयामि। यमग्निरग्निभिस्करच्छन्नस्तपतु सूर्यः संवातो वात्परप अपसृतः ॐ मन्दाय नमः धूपमाघ्रापयामि। शमग्निरग्निभिस्करच्छन्नस्तपतु सूर्यः संवातो वात्परप अपसृतः ॐ निःस्पृहाय नमः दीपम् दर्शयामि। धूपदीपानन्तरम् शुद्ध आचमनीयम् समर्पयामि। शमग्निरग्निभिस्करच्छन्नस्तपतु सूर्यः संवातो वात्परप अपसृतः ॐ तामसाय नमः अमृतनैवेद्यम् समर्पयामि। मध्ये मध्ये पानीयम् समर्पयामि। हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि पुनराचमनीयम् समर्पयामि। शमग्निरग्निभिस्करच्छन्नस्तपतु सूर्यः संवातो वात्परप अपसृतः ॐ कृष्णवपुषे नमः। पूगीफलसमायुक्तम् नागवल्लीरलैर्युतम् कर्पूरचूर्णसंयुक्तम् ताम्बूलम् प्रतिगृह्यताम् इति ताम्बूलम् समर्पयामि। शमग्निरग्निभिस्करच्छन्नस्तपतु सूर्यः संवातो वात्परप अपसृतः ॐ शनैश्चराय नमः। वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन्यदास्ते इति नीराजनम् दर्शयामि। शमग्निरग्निभिस्करच्छन्नस्तपतु सूर्यः संवातो वात्परप अपसृतः ॐ शनैश्चरग्रहाय नमः। धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्चतस्रः तमेवम् विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते इति वेदोक्तमन्त्रपुष्पम् समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रदर्श्यन्ति प्रदक्षिणम् पदे पदे। पापोऽहम् पापकर्माहम् पापात्मा पापसम्भवः त्राहि माम् कृपया देव शरणागतवत्सला। अन्यथा शरणम् नास्ति त्वमेव शरणम् मम। तस्मात् कारुण्यभावेन रक्ष रक्ष शनैश्चर इति आत्मप्रदक्षिणनमस्कारान् समर्पयामि। यस्य स्मृत्या च नामोक्त्या तपः पूजा क्रियादिषु न्यूनम् सम्पूर्णताम् याति सद्यो वन्दे तमच्युतम्। मन्त्रहीनम् क्रियाहीनम् भक्तिहीनम् शनैश्चर यत्पूजितम् मया देव परिपूर्णम् तदस्तु ते। अनया ध्यानावाहनादिषोडशोपचारपूजया भगवान् सर्वात्मकः ज्येष्ठा देवी सहित
श्रीशनैश्चरग्रहदेवता सुप्रीतो सुप्रसन्नो वरदो भवतु यूनाचरित्रम् सकलम् स्वगुणम् करोतु एतत्फलम् परमेश्वरार्पणमस्तु ज्येष्ठा देवी सहित श्रीशनैश्चरप्रसादम् शिरसा गृह्णामि। श्रीशनैश्चरग्रहदेवता पूजाविधानम् सर्वम् सम्पूर्णम्। शनैश्चरकथापारायणम् कदाचित् कोसले देशे शनिपीडासमुद्भवम् महद्बभूव दुर्भिक्षम् कष्टम् द्वादशवार्षिकम् रोहिणीशकटम् भित्त्वा गच्छन्तम् सूर्यनन्दनम् दुर्भिक्षकारणम् ज्ञात्वा राजा दशरथोययौ दिवि तिष्ठस्तरुरुधे संहारास्त्रेण राघवः शनिस्तदा प्रसन्नोऽभूद्याचयत्वम् वरम् महत्। दशरथ उवाच नमः कृष्णाय नीलाय श्वेतकण्ठनिभाय च नमः पुरुषगात्राय स्थूलरोमाय ते नमः नमो मन्दगते तुभ्यम् निःस्पृहाय नमो नमः नमो नित्यक्षुदार्ताय सदा तृप्ताय ते नमः तपसा दग्धदेहाय नित्ययोगचराय च नमस्ते ज्ञाननेत्राय शत्यापायार्कसूनवे। शनिरुवाच तुष्टोऽहम् तव राजेन्द्र तपसा पौरुषेण च दास्यामि ते वरम् भद्रम् निश्चयाद्रघुवंशया। दशरथ उवाच अद्य प्रभृतिपिङ्गाक्षपीडाकार्यम् न ते मम जगत्त्रये त्वया नाथपीडितो दुःखितो जनः तस्माज्जगत्त्रयम् देव रक्षणीयम् त्वया नघ। शनिरुवाच ग्रहाणामहमेको हि मलधीनाग्रहाः सदा तपसा तव तुष्टोऽहम् पीडाम् न च करोम्यहम्। दशरथ उवाच भगवान् केन विधिना त्वदीयाराधनम् भवेत् येन तुष्टोऽसि पिङ्गाक्ष तत्सर्वम् वक्तुमर्हसि। शनिरुवाच श्रावणे मन्दवारेषु दन्तधावनपूर्वकम् स्नानम् सुगन्धतैलेन नित्यकर्म समाचरेत् कर्तव्यम् सर्ववारेषु तेन तुष्टास्म्यहम् नृपा शुचिर्भूत्वा शमी वृक्षम् गत्वा तत्रैव पूजयेत् तदभावेन राजेन्द्र गत्वा श्रद्धम् प्रपूजयेत् तिलराशौ प्रतिष्ठाप्य धनुराकारमण्डले प्रतिमाम् मम सौवर्ण्यनीलरत्नविभूषितम् शमग्निरिति मन्त्रेण प्रजापतियमान्वितम् तत्र सम्पूज्य माम् राजन् गन्धपुष्पाक्षतादिभिः धूपदीपैश्च नैवेद्यैस्ताम्बूलप्रार्थनादिभिः वेष्टयेत्सप्तसूत्रैश्च नमस्कारांस्तथैव च सप्तप्रदक्षिणम् कृत्वा श्रुत्वा पुण्यकथामिमाम् एवम् विधानम् त्रयस्त्रिंशन्मन्दवारान् कुरुष्व ततः शान्तिम् च मे वारे कुर्यादुद्यापनम् शुभम्। आचार्यम् वरमेत्यत्र श्रोत्रियम् वेदपारकम् सुवर्णस्य शमी वृक्षम् तदभावेतु पिप्पलम् मदीयाम् प्रतिमाम् कुर्याल्लोहप्रचुरसंयुताम् द्विभुजम् दीर्घदेहम् च दण्डपाशधरम् तथा सर्पसूत्रधरम् सप्त कृष्णवस्त्राणि वेष्टयेत् पिङ्गाक्षम् नीलदेहम् च श्वेतग्रीवम् तदार्चयेत्
उपवीतादिभिर्द्रव्यै पूर्व तद्देवमर्चयेत् शमग्ररिति मन्त्रेण हुवे दष्टादिकम् शतम् कृशरान्नम् भावयेत्तु तेनैव बलिमुद्धरेत् कृष्णाम् धेनुम् स वत्साम् च दद्यादधपयस्विनीम् सप्त विप्रान् समभ्यर्च गन्धपुष्पफलादिभिः वस्त्राणि दक्षिणाम् चैव यथाशक्तिप्रदापयेत् तिलमाशविश्रान्नैर्भोजयेद्विजसप्तमान् तेषाम् गृहाशिषः पश्चाद्भुञ्जीयाद्बन्धुभिस्तदा सवस्त्रप्रतिमाम् चैव आचार्याय निवेदयेत् एवम् कृतेऽथ राजेन्द्र सर्वाभीष्टम् ददाम्यहम् यपेदिदम् पठेत् श्रोत्रम् भक्त्या चैव कृताञ्जलिः सप्त जन्मानि राजेन्द्र तस्मैश्वर्यम् भविष्यति पुत्रपौत्रयुतो नित्यम् ततो मोक्षमवाप्स्यति शुष्ट्रोऽहम् तव राजेन्द्र पीडाम् च न करोम्यहम् गोचारेवाथ वर्गेऽपि विषमस्थो यदा शनिः तुष्टो राज्यप्रदस्सस्यम् क्रुद्धो राज्यापकारकः जन्मस्थो द्वादशस्थो वा अष्टमे वापि कुत्रचित् सर्वदा मन्दवारेषु तिलधान्यप्रदानतः शनैश्चरोऽहम् सुप्रीतः ग्रहपीडा निवारयेतु श्रावणे मन्दवारेषु पूजितोऽहम् सुखप्रदः ब्रह्मा शिवो हरिश्चैव मुनयः सनकादयः लक्ष्मीरुमा च सावित्री मुनिपत्न्यश्च वैशुभाः रूपा अन्ये मया सर्वे राज्यभ्रष्टाश्च पीडिताः देवाश्च नगरग्रामा गजोष्ट्रावाजिनस्तथा तावद्दृष्ट्या मया दृष्ट्वा नाशनम् यान्ति तत्क्षणात् अतो मया पीडितानाम् मनुष्याणाम् नराधिपा परिहर्तुम् न शक्ताश्च ब्रह्म विष्णुमहेश्वराः इति श्रुत्वा शनैर्वाक्यम् राजा परमहर्षितः प्रदक्षिणम् नमस्कृत्य वरम् प्राप्य पुरम् ययौ गत्वा स्वनगरम् राज्ञा पूजितो वै शनैश्चरः श्रावणादिषु वारेषु प्रसन्नो भूच्छनैश्चरः पृथ्वीपतिरभूद्राजा ग्रहराजप्रसादतः य इदम् प्रातरुद्धाय सौरिवारे सदार्चयेत् तस्याभीष्टप्रदो मन्दो भविष्यति न संशयः स्त्रियो वा पुरुषेणापि शनैश्चरव्रतम् कृतम् मुच्यते सर्वपापेभ्यः सर्वाभीष्टम् लभेक्षणात् ब्राह्मणो वेदसम्पूर्णः क्षत्रियो राज्यमाप्नुयात् वैश्यास्तु लभते लक्ष्मीम् पुत्रार्थी पुत्रमाप्नुयात् काम्यार्थी लभते कामान् मोक्षार्थी लभते गतिम् मुच्यते सर्वपापेभ्यो ग्रहलोकम् स गच्छति इति स्कान्दपुराणान्तर्गत शनैश्चरकथापारायणम् सम्पूर्णम्। नमस्ते कोणसंस्थाय पिङ्गणाय नमोऽस्तु ते नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते नमस्ते रौद्रदेहाय नमस्ते चान्तकाय च नमस्ते यमसंज्ञाय नमस्ते सौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते प्रसादम् कुरु मे देव दीनस्य प्रणतस्य च। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलम् परस्मै नारायणायेति समर्पयामि।
स्वस्ति प्रजाभ्यः परिपालयन्ताम् न्यायेन मार्गेण महिम् महीषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यम् लोकाः समस्ताः सुखिनो भवन्तु।